अवरुन्धते वावरुन्धते रात्रावधिरात्रोरुन्धते वावरुन्धते दिरात्रौ रात्रावधिरात्रो रुन्धते रुन्धते रात्रावभितो भितो दिरात्रो रुन्धते रुन्धते दिरात्रावभितः भितो भितो दिरात्रावधिरात्रावभितो भवतो भवतो भितो दिरात्रावधिरात्रावभितो भवतः भवतो भवतो भितो भितो भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य भवतो भितो भितो भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य भवतो भवतो ब्रह्मवर्चसस्य परिगृहेत्ये परिगृहेत्ये ब्रह्मवर्चसस्य भवतो भवतो ब्रह्मवर्चसस्य परिगृहेत्ये ब्रह्मवर्चसस्य परिगृहेत्ये परिगृहेत्ये ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य परिगृहेत्ये वर्चसस्येति ब्रह्मवर्चसस्य परिगृहेत्यामिति परिगृहेत्ये श्रीमेकावरुन्धे श्रीदेवाते भुवन्निवे